నారాయణీయం దశకం 69. केशपाशधृतपिञ्चिकावितति सञ्चलन्मकरकुण्डलं हारजालवनमालिकाललितमङ्गरागगनसौरभम् पीतचेलधृतकाञ्चिकाञ्चितमुदञ्चदं सुमणिनोपुरम् रासकेळिपरिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डलेऽथ परिमण्डले अन्तरा सकलसुन्दरी युगळमिन्दिरारमणसञ्चरन् मञ्जुलां तदनुरासकेळिमयि कञ्जनाभसमुपाददाः वासुदेव तव भासमानमिह रासकेळिरससौरभम् दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेसलविलासिनी शतसमावृता नाकतो युगपदागता वियतिवेगतोत सुरमण्डली वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपादकृतताळमेळन मनोहरम् पाणिसङ्क्वणितकङ्कणं च मुहुरं स्वसबिलं तकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेळिरसडम्बरम् श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेथ ललिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमोन्मिषद्दिविशदाङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम् स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव कान्तिभारमुकुलेक्षणा काचिदाचलितकुन्तला नवपटीरसारघनसौरभम् वञ्चनेन तव सञ्चुचुम्बभुजवञ्चितोरुपुलकाङ्कुरा कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य ददुरङ्गनः किमु न सम्मदोन्मददशान्तरम् गानमीशविरतं क्रमेण किल वाद्यमेळनमुपारतम् ब्रह्मसम्मदरसाकुलाः सदसि केवलं ननृतुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केळिसंहृदित निर्मलाङ्गनवगर्मलेश सुभगात्मनाम् मन्मता सहनचेतसां पशुपयोषितां सुकृतचोदितः तावदाकलितमूर्तिराददित मारवीरपरमोत्सवान् केळिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीशननु सूरजापयसि चारुनाम विहृतं व्यताः काननेऽपि च विसारिचि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनीरितिः यामिनीषु खलु कामनीयकनिधे भवान्
पूर्णसम्मदरसार्णवं कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय कृष्ण परिपाहि माम् ॐ नमो नारायण ॐ नमो नारायण ॐ नमो नारायण नारायण अखिलगुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।